श्रीमते रामानुजाय नमः। अथ षष्ठोऽध्यायः। सूत उवाच एवं निशम्य भगवान् देवर्षेर्जन्म कर्म च भूय पप्रच्छतं ब्रह्मन् सत्यवती सुतः। एवं निशम्य भगवान् देवर्षेर्जन्म कर्म च भूय पप्रच्छतं ब्रह्मन् व्यासः सत्यवती सुतः। व्यास उवाच भिक्षुभिर्प्रवसिते विज्ञानादिश्रीभिस्तव वर्तमानो वयस्याद्ये तथा किमकरोत् भवान् स्वायंभुवकया वृत्त्या वर्धितं ते परं वयः कथं चेदम् उदस्राक्षीः काले प्राप्ते कलेवरं प्राक्कल्पविषयामेतां स्मृतिं ते मुनिसत्तम न ह्येष व्यवधात् काल एष सर्वनिराकृतिः। नारद उवाच भिक्षुभिर्विप्रवसिते विज्ञानादिश्रीभिर्मम वर्तमानो वयस्याद्ये तत् एतदकारशम् एकात्मजा मे जन्नी योषिन्मूढा च किङ्करी मय्यात्मजेनन्यगतौ चक्रे स्नेहानुबन्धनं सा स्वतन्त्रा न कल्पाद्सीद्योगक्षेममेच्छति ईशस्य हि वशे लोको योषादारुमयि यथा अहं च तद्ब्रह्मकुले ऊषिवांस्तदुपेक्षया दिग्देशकालाव्युत्पन्नो बालकः पञ्चहायनः एकदा निर्गतां गेहात् दुहन्तीं निशिगां पथि सर्पो दशत्पदात् स्पृष्टः कृपणां कालचोदितः तदा तदमहीशस्य भक्तानां शमभीसतः अनुग्रहं मन्यमानः प्रातिष्ठं दिशमुत्तरां स्फीताञ्जनपदांस्तत्र पुरग्रामव्रजाकरान् खेटकर्वटवाटीश्च वनान्युपवनानि च चित्रधातुविचित्राद्रीणि भग्नभुजद्रुमान् जलाशयान् शिवजलान् नलिनीः सुरसेविताः चितस्वनैः पत्ररथैः भ्रमरश्रियः नलवेणुशरस्तन्बकुशकीचकगह्वरम् एक एवातियातोऽहम् अद्राक्षं विपिनं महत् घोरं प्रतिभयाकारं व्यालोलूक शिवाजिरं परिश्रान्तोन्द्रियात्माहं त्रिट्परीतो बुभुक्षितः स्नात्वा पीत्वा हृदे नद्या उपस्पृष्टो गतश्रमः तस्मिन् निर्मोदितेरण्ये पिप्पलोपस्थ आश्रितः आत्मानात्मानम् आत्मस्थं यथा श्रुतम् अचिन्तयं ध्यायतश्चरणाम्भोजं भावनिर्जितचेतसा औत्कण्ठ्याश्रुकलाक्षस्य हृद्यासीन्मेषणैर्हरिः प्रेमातिभिरनिर्भिन्न पुलकाङ्गोतिनिर्वृतः आनन्दसंप्लवे लीनो नापश्यम् उभयं मुने रूपं भगवतो यत्तन्मनः कान्तं शुटापहम् अपश्यन् सहसोत्तस्थे वैक्लव्याद् दुर्मणा इव दिदृक्षुस्तदहं भूयः प्रणिधाय मनोहृदि वीक्षमाणोऽपि नापश्यम् अवितृप्त इवातुरः एवं यतन्तं विजने मामाहागोचरो गिरां गम्भीरश्लक्ष्णया वाचा शुचप्रशमयन्निव हन्तास्मिन् जन्मनि भवान् मां द्रष्टुमिहार्हति अविपक्वकषायानां दुर्दर्शोऽहं कुयोगिनां सकृद्यद्दर्शितं रूपम् एतत् कामाय तेन घ मत्कामशनकैः साधु सर्वान् मुञ्चति हृत्शयान् सत्सेवया दीर्घयापि जाता मयि दृढा मतिः हित्वा वद्यमिमं लोकं गन्तामज्जनतामसि मतिर्मयि निबद्धेयं न विपद्येत कर्हिचित् प्रजासर्गनिरोधेऽपि स्मृतिश्च मदनुग्रहात् एतावद् उत्वोपरराम तन्महद्भूतं नभोलिङ्गमलिङ्गम् ईश्वरम् अहं च तस्मै महता महीयसे शीर्ष्णावनामं विदधेनुकम्पितः नामान्यनन्तस्य हतत्रपः पठन् गुह्यानि भद्राणि कृतानि च स्मरन् गां पर्यटन् स्तुष्टमना गतस्पृहः कालं प्रतीक्षन् विमदो विमत्सरः एवं कृष्णमतेर्ब्रह्मन् नासक्तस्यामलात्मनः कालप्रादुर्भूत्काले तडित्सौदामनी यथा प्रयुज्यमाने मयि तां शुद्धां भागवतीं तनुम् आरब्धकर्मनिर्वाणो न्यपतत् पाञ्चभौतिकः कल्पान्त इदमादाय शयानेभ्य स्युदन्वतः शिशयिशोर् अनुप्राणं विविशेन्तरहं विभोः सहस्रयुगपर्यन्ते उत्थायेदं सिसृक्षतः मरीचिमिश्रा ऋषयः प्राणेभ्योऽहं च जज्ञिरे अन्तर्बहिषलोकान् स्त्रीन् पर्येम्यस्कन्दितव्रतः अनुग्रहान् महाविष्णोर् अविगात गति क्वचित्
देवदत्तामिवाम्बीनां स्वरब्रह्मविभूषितां मूर्छयित्वा हरिकथां गायमानश्चराम्यहं प्रगायतः स्ववीर्याणि तीर्थपादप्रियश्रवाः आहूतविमे शीघ्रं दर्शनं याति चेदसि एतद्ध्यातुरचित्तानां मात्रा स्पर्शेच्छया मुहुः भवसिन्धुप्लवो दृष्टो हरिचर्यानुवर्णनं यमादिभिर्योगपथैः कामलोभहतो मुहुः मुकुन्दसेव्या यद्वत् तथात्माद्धा न शाम्यति सर्वं तदिदम् आख्यातं यत्पृष्टोऽहं त्वया नघ जन्मकर्मरहस्यं मे भवतश्चात्मतोषणं सूत उवाच एवं सम्भाष्य भगवान् नारदो वासवीसुतम् आमन्त्र्य वीणां रणयन् येयौ यादृच्छिको मुनिः अहो देवर्षिर्धन्योऽयं यत्कीर्तिं शार्ङ्गधन्वनः गायन्माद्यन्निदं तन्त्र्या रमयत्यातुरं जगत् अहो देवर्षिर्धन्योऽयं यत्कीर्तिं शार्ङ्गधन्वनः गायन्माद्यन् इदं तन्त्र्या रमयत्यातुरं जगत्। हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे षष्ठोऽध्यायः। सर्वं श्रीकृष्णार्पणमस्तु।